नमः ॐ नमः प्राच्यै दिशे याश्च देवता एतस्याम् प्रतिवसन्ति एताभ्यश्च नमः नमो दक्षिणायै दिशे याश्च देवता एतस्याम् प्रतिवसन्ति एताभ्यश्च नमः नमः प्रतीच्यै दिशे याश्च देवता एतस्याम् प्रतिवसन्ति एताभ्यश्च नमः नम उदीच्यै दिशे याश्च देवता एतस्याम् प्रतिवसन्ति एताभ्यश्च नमः नम ऊर्ध्वायै दिशे याश्च देवता एतस्याम् प्रतिवसन्ति एताभ्यश्च नमः नमोधरायै दिशे याश्च देवता एतस्याम् प्रतिवसन्ति एताभ्यश्च नमः नमो वान्तरायै दिशे याश्च देवता एतस्याम् प्रतिवसन्ति एताभ्यश्च नमः नमो गंगा यमुनयोः मध्ये ये वसन्ति ते मे प्रसन्नात्मानः चिरञ्जीवितम् वर्धयन्ति नमो गंगा